अभिवादये, अहमस्मि गवीश द्विवेदी, अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणेस्मिन्। अथ वार्ताः। यदि कस्यचित् जनस्य पार्श्वे अवैधधनमस्ति तर्हि अद्य प्रभृति आगामि मासचतुष्टयं यावत् अवैधधनं वैधधनत्वेन परिवर्तितुम् एको अवसरो वर्तते। प्रशासनस्य नूतनयोजनायाः अन्तर्गतं यदि देशे कस्यचित् जनस्य पार्श्वे अवैधधनमस्ति तर्हि जून मासस्य प्रथमदिनाङ्कात् आगामि मासचतुष्टयं पर्यन्तम् अवैधधनविषयकं विवरणं प्रस्तूय पञ्चचत्वारिंशन्मितं करं प्रदाय स्वीयधनं वैधीकर्तुं शक्यन्ते। एतदर्थं तेषां विरुद्ध्य व्यवहारो नैव भविष्यति। आर्थिकगतिविधीन् सरलीकर्तुं व्यापारिणां कृते अनुकूलपरिवेशनिर्माणार्थं प्रशासनस्य प्रयासानां परिणामाः प्राप्यन्ते। विगत वित्तवर्षे देशस्य मध्यमानविकासमितिः प्रतिशतं 7.6 मिता सञ्जाता। वर्षेस्मिन् जनवरी मासात् मार्च मासपर्यन्तं मितिरियं प्रतिशतं 7.9 मितस्य सर्वोच्चस्तरे अवर्तत। केन्द्रीय सांख्यिकी संघटनद्वारा प्रसारितं विवरणानुसारं वर्षेस्मिन् मार्च मासे समाप्तिंगते वित्ताब्दे विकासमितिः प्रतिशतं 7.6 मिता अवर्तत। महाराष्ट्रस्य पुलगामस्थले सेनायाः आयुधभाण्डारगृहे दुरापन्ने भीषणाग्निकाण्डे अधिकारिद्वयं 16 जनाश्च मृत्युमुपगताः। रक्षामन्त्री मनोहरपर्रिकरः, सेनाप्रमुखः दलवीरसिंहश्च घटनास्थलं निरीक्षितवन्तौ। अग्निप्रज्वलनघटनायाः कारणानि अन्वीक्षितुं सेनया आदिष्टमस्ति। अस्यां दुर्घटनायां मृत्युपगतेभ्यः जनेभ्यः प्रधानमन्त्रिणा संवेदना प्रकटिता। आयादधिकसम्पत्तिसन्धारणप्रकरणे तमिलनाडुमुख्यमन्त्रिणं जे जयललितां विरुध्य अद्य सर्वोच्चन्यायालयेन वादश्रवणं विधास्यते। प्रकरणेऽस्मिन् AIADMK प्रमुखायाः अपरस्य जनत्रयस्य च विमुक्तिं विरुध्य कर्णाटकद्वारा प्रस्तुतां समाह्वानयाचिकाम् अभिलक्ष्य न्यायालयेन वादश्रवणं विधीयते। सम्प्रति दृतवार्ताः। जापानस्य 6 दिवसीय यात्रा निरतः अरुण जेटली द फ्यूचर ऑफ एशिया कार्यक्रमे अब्रवीत् यत् GST इति वस्तु सेवा करः एको राष्ट्रीय करः भविष्यति। करोऽयं पृथक् पृथक् राज्यकराणां केन्द्रीय करस्य च स्थानं ग्रहीष्यति। विदेश मंत्री सुषमा स्वराजः गतदिने नवदिल्ल्यां अभिक्रिये जनान् सम्मिल्य तेषां समस्याः अशृणोत्। श्रीमती स्वराजेन उदीरितं यत् कांगो देशीय छात्रस्य मृत्यु प्रकरणं जातीय हिंसा नास्ति। प्रधानमंत्री नरेन्द्र मोदी गतदिने राष्ट्रीय राजधान्यां दिल्ल्यां दूतावास प्रमुखाणां सप्तमं सम्मेलनं सम्बोधितवान्। अवसरे अस्मिन् असौ प्रावोचत् यत् विगत वर्षद्वये भारतस्य छविः भूयोऽपि रचनात्मिका जाता अस्ति। कृषकाणाम् आयं द्विगुणीकर्तुं प्रशासनस्य प्रतिबद्धतां पुनः व्याहरन् केन्द्रीय कृषि मंत्री राधामोहन सिंहः प्रतिपादयत् यत् आगामि वर्षद्वये सर्वेभ्यः कृषकेभ्यः मृदा स्वास्थ्य प्रपत्र प्रदानार्थं प्रशासनं संरक्षयति। तेनोदीरितं यत् कृषकाः जैविक कृष्यर्थं प्रोत्साहयन्ते। भाजपाध्यक्षः अमित शाहः गतदिने उत्तरप्रदेशस्य इलाहाबादे सरदार पटेल कृषक महासम्मेलने सहभागित्वं निर्वहत्। अवसरे अस्मिन् तेनोदीरितं यत् विधानसभा निर्वाचनेषु तद्दलं समाजवादीदलं प्रबलतया प्रत्युत्तरिष्यति। सिक्किम राजधान्यां गंगटोक नगर्यां विभिन्न समुदायानां उपवेशनमेकं सम्बोधयन् सूचना प्रसारण राज्यमन्त्री राजवर्धन सिंह राठौरः अब्रवीत् यत् देशस्य विकासः सिक्किम सदृशानां राज्यानां विकासेन सह सम्बद्धोऽस्ति। प्रशासनस्य वर्षद्वयपूर्तिमभिलक्ष्य केन्द्रीय मंत्री राजीव प्रताप रूढी स्वीय मंत्रालयस्य कार्यविवरणं प्रस्तुतवान्। तेनोदीरितं यत् अधुनावधि भूयोऽपि 1 कोटि जनाः प्रशिक्षिताः। केन्द्रीय स्वास्थ्य सेवानां चिकित्सकानां सेवानिवृत्तेः आयुं 65 वर्षात्मकं विधातुं स्वास्थ्य मंत्रालयस्य प्रस्तावः प्रधानमन्त्रिणा अनुमोदितः। प्रस्तावोऽयं गतदिने प्रवर्तितः। उपराष्ट्रपतिः हामिद अंसारी मोरक्को प्रधानमन्त्रिणम् अमिलत्। भारत मोरक्को देशयोर्मध्ये सन्धिद्वयं हस्ताक्षरितम्। भारतस्य बैडमिंटन क्रीडिका साइना नेहवालः इण्डोनेशिया ओपन स्पर्धायाः द्वितीय चक्रं प्राविशत्। तया चीन देशीया क्रीडिका पराजिता। वार्ता संस्करणमेतत् सम्पद्यते। अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।